प्रतिपलं मम संस्मरणं स्मरणे मात्रं त्वं हृदयस्य मां वार्तां कथयाम्यहं कम् प्रतिपलं मम संस्मरणं स्मरणे मात्रं त्वं हृदयस्य मां वार्तां कथयाम्यहं कम् तव मम मम तव एक प्राणः किं कुर्याम् भ्रमाणि नित्यानि गायानि लेखानि तव कृते किं कुर्याम् शनैः शनैः मम जीवने आगच्छ शनैः शनैः मम हृदयं चोरय त्वत्तः प्रेमकति मे शुभ्रे प्रियतमे सते मेलने जानीहि ज्ञापने सायं हि तत् कार्यं हि तत् त्वां विना सुरमे निद्रा नहीं त्वारामो नहीं त्वां विना सुप्रिये सायं हि तत् कार्यं हि तत् त्वां विना सुरमे निद्रा नहीं त्वारामो नहीं त्वां विना सुप्रिये तव मम मम तव एक प्राणः किं कुर्याम् भ्रमाणि नित्यानि गायानि लेखानि तव कृते किं कुर्याम् शनैः शनैः मम जीवने आगच्छ शनैः शनैः मम हृदयं चोरय त्वत्तः प्रेमकति मे शुभ्रे प्रियतमे सते मेलने जानीहि ज्ञापने तव मम योगजीवने सुसयोग श्रावयामि तमहं तु सर्वान् त्वं दूरेऽहम् एकाकी सखीर् प्रार्थये सदा परमेशा त्वां विना दिनं मम गतमेकवर्ष मम भवतु दशा स्थितिं स्वां सर्वां मम ज्ञापय प्रत्यवर्तय कदापि त्वं मम पार्श्वे दिनो क्षयेऽहं किल खिद्येऽहं त्वां विना सुरमे प्राप्य सर्वं गतं मे त्वां विना सुप्रिये क्षयेऽहं किल खिद्येऽहं त्वां विना सुरमे प्राप्य सर्वं गतं मे त्वां विना सुप्रिये तव मम मम तव एक प्राणः किं कुर्याम् भ्रमाणि नित्यानि गायानि लेखानि तव कृते किं कुर्याम् शनैः शनैः मम जीवने आगच्छ शनैः शनैः मम हृदयं चोरय त्वत्तः प्रेमकति मे शुभ्रे प्रियतमे सते मेलने जानीहि ज्ञापने।